प्यारे भक्तों, हनुमान जी को सदैव संकटों को हरने के लिए जाना जाता है और आज जिन्हें यह वीडियो प्राप्त हुआ है वह सबसे भाग्यशाली व्यक्ति हैं, क्योंकि उनके जीवन से हमेशा के लिए हर प्रकार का संकट दूर होने वाला है। आज हम आपको जो मंत्र सुनाने वाले हैं वह सबसे शक्तिशाली मंत्र है जो सभी प्रकार के सुख एवं दुखों को दूर करने के लिए जाना जाता है। आज शनिवार की रात यदि आप इस मंत्र को सुनकर सोएंगे तो आपका जीवन हमेशा के लिए बदल जाएगा। आज केवल आपको इस मंत्र को सुनकर अपनी मनोकामना को हनुमान जी के आगे रखना है। जब आप ऐसा करेंगे तब आपकी हर मनोकामना स्वयं हनुमान जी पूरा करेंगे। आपका हर प्रकार का दुख हमेशा के लिए मिट जाएगा। धन की कोई भी कमी आपके जीवन में नहीं रहेगी। हर कार्य स्वयं आपके जीवन में पूरे होने लगेंगे। बस इस बात का विशेष ध्यान रखना कि इस मंत्र को पूरा 108 बार सुनना है, तभी इस मंत्र के द्वारा आपको फल की प्राप्ति होगी। तो चलिए इस मंत्र की शुरुआत करते हैं। मम सर्वे कार्याणि सिद्ध्यन्तु, मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु, मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु, मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु, मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु, मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु, मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु, मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु, मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु, मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु, मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु, मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु, मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु, मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु, मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु, मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु, मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु,
मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि
सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु।
मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु
मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु।
मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु।
मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु।
मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु।
मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिं ननु
प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुःखानि सदा समाप्तिं ननु प्रददातु।
मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु मम सर्वे दुःखानि सदा समाप्तिम् अनुप्रददातु मम सर्वे कार्याणि सिद्ध्यन्तु
मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु। मम सर्वे कार्याणि सिद्ध्यन्तु। मम सर्वे दुखानि सदा समाप्तिम् अनुप्रददातु।